ॐ अन्नपूर्णाय नमः ॐ शिवायै नमः ॐ देव्यै नमः ॐ भीमायै नमः ॐ पु्यै नमः ॐ सरस्वत्यै नमः ॐ सर्वज्ञायै नमः ॐ पार्वत्यै नमः ॐ दुर्गायै नमः ॐ सर्वान्य नमः ॐ शिववल्लभायै नमः ॐ वेदवेद्यायै नमः ॐ महाविद्यायै नमः ॐ विद्याधात्र्यै नमः ॐ विशारधाय नमः ॐ कुमार्यै नमः ॐ त्रिपुरायै नमः ॐ बालायै नमः ॐ लक्ष्म्यै नमः ॐ श्रियै नमः ॐ भयहारिण्यै नमः ॐ भवान्यै नमः ॐ विष्णुजनन्यै नमः ॐ ब्रह्मादिजनन्यै नमः ॐ गणेशजनन्यै नमः ॐ शक्त्यै नमः ॐ कुमारजनन्यै नमः ॐ शुभायै नमः ॐ भोगप्रधाय नमः ॐ भगवत्यै नमः ॐ भक्ताभीष्टप्रदायिन्यै नमः ॐ भवरोगहरायै नमः ॐ भव्यायै नमः ॐ शुभ्रायै नमः ॐ परममङ्गलायै नमः ॐ भवान्यै नमः ॐ चञ्चलायै नमः ॐ गौर्यै नमः ॐ चारुचन्द्रकणाधराय नमः ॐ विशालाक्ष्यै नमः ॐ विश्वमात्रे नमः ॐ विश्ववन्द्यायै नमः ॐ विलासिन्यै नमः ॐ आर्यायै नमः ॐ कल्याणनिलयाय नमः ॐ रुद्राण्यै नमः ॐ कमलासनायै नमः ॐ शुभप्रधायै नमः ॐ शुभयै नमः ॐ अनन्तायै नमः ॐ वृत्तपीनपयोदराय नमः ॐ अम्बायै नमः ॐ संसारमदन्यै नमः ॐ सर्वमङ्गलाय नमः ॐ विष्णुसंसेवितायै नमः ॐ सिद्धायै नमः ॐ ब्रह्मण्यै नमः ॐ सुरसेवितायै नमः ॐ परमानन्ददायै नमः ॐ शान्त्यै नमः ॐ परायै नमः ॐ आनन्दप्रदायिन्यै नमः ॐ परोपकारिनिराताय नमः ॐ परमायै नमः ॐ भक्तवत्सलायै नमः ॐ पूर्णचन्द्राभवादनाय नमः ॐ पूर्णचन्द्रनिवांशुकाय नमः ॐ शुभलक्षणसम्पन्नाय नमः ॐ शुभानन्दगुणार्णवायै नमः ॐ शुभसौभाग्यनिनयाय नमः ॐ शुभधायै नमः ॐ प्रतिप्रियायै नमः ॐ चण्डिकायै नमः ॐ चण्डीमधन्यै नमः ॐ चण्डदर्पनिवारिण्यै नमः ॐ मार्ताण्डनयनाय नमः ॐ साध्वीयै नमः ॐ चन्द्राग्निनयनायै नमः ॐ सत्यै नमः ॐ पुण्डरीकहरायै नमः ॐ पूर्णाय नमः ॐ पुण्यदायै नमः ॐ पुण्यरूपिण्यै नमः ॐ मायातीताय नमः ॐ श्रेष्ठमायायै नमः ॐ श्रेष्ठधर्मात्मवन्दिताय नमः ॐ असृष्ट्यै नमः सङ्गरहितायै नमः ॐ सृष्टिहेतवे नमः ॐ कपर्दिन्यै नमः ॐ वृषारूढाय नमः ॐ शूलहस्तायै नमः ॐ स्थितिसंहारकारिण्यै नमः ॐ मन्दास्मिताय नमः ॐ स्कन्दमात्रे नमः ॐ शुद्धचित्तायै नमः ॐ मुनिस्तुतायै नमः ॐ महाभगवत्यै नमः ॐ दक्षायै नमः ॐ दक्षाध्वरविनाशिन्यै नमः ॐ सर्वार्धदात्र्यै नमः ॐ सावित्र्यै नमः ॐ सदाशिवकुटुम्बिन्यै नमः ॐ नित्यसुन्दरसर्वाङ्ग्यै नमः ॐ सच्चिदानन्दलक्षणायै नमः श्री अन्नपूर्णादेवी सम्पूर्णम्